चतुर्वागीहि वा यतिरपि जटी वा तदितरो नरो वा ह्यः कश्चिद्भवतु भव किं तेन भवति यदीयं मृत्पद्भं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि गुहायाङ्गेः वा बहिरपि वने वा दृशिकरे जले वा वह्नौ वा वसतु वसथे किं वद फलम् सदा यस्यैवान्धःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निजभजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितम् मधन्यः को दीनस्तव कृपण रक्षाति निपुणः त्वधन्यः को वामे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धु पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपि मशक्तो यदि भवान् शिरस्तद्भिधात्रं न खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करणखमुखे नैव लुलितम् विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरः चतुष्कं संरक्षं स खलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशद कृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः फलाद्भा पुण्यानां मयि करुणया वात्मयि विभो प्रसन्नेऽपि स्वामिन् भवदमल पादाब्जयुगलम् कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां निलिम्पानां श्रेणिर्निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीम् वहन्तस्तन्मूलां पुनरपि भजन्ते हरिमुखाः यद्वा दाक्षिण्यं तव शिव मदाशा च कियतीसि कदा भामद्रक्षां वहसि करुणापूरितदृशा दुराशा भूयिष्ठे दुरधिपगृह भारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतयेः वदेयं प्रीतिश्चेत्थव शिव कृतार्थः खलु वयम् सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशा शाखा सटति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदय कपिमत्यन्तचपलम् दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो